इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् विकसित भारत युवनेत्री संवादः देशस्य यूनः राष्ट्रस्य विकासयात्रायां सम्मिलितुम् अद्वितीयः उपक्रमः अस्ति। प्रधानमन्त्री श्वः 300 युवनेतृभिः सह संवादं करिष्यति। गृहमन्त्री अमितशाह देशे मादकपदार्थानां समस्यायाः निराकरणाय केन्द्रस्य राज्यसर्वकाराणां च दृढप्रयासानाम् आह्वानम् अकरोत्। अयोध्यायां श्रीरामजन्मभूमि मन्दिरे प्राणप्रतिष्ठायाः वर्षपूर्तौ त्रिदिवसीयः प्रतिष्ठा द्वादशी उत्सवः अद्य आरब्धः। सम्पूर्णम् उत्तरभारतं शीतेन प्रभावितं वर्तते। लद्दाखे तापमानं शून्यतः 31 डिग्री सेल्सियस् मितं न्यूनताङ्गतम्। अपि च मलेशिया ओपन बैडमिंटन प्रतिस्पर्धायां पुरुषयुगलवर्गे उपान्त्यचक्रे दक्षिणकोरिया दलेन भारतस्य सात्विक साईराज रेंकीरेड्डी चिराग शेट्टी इत्यनयोः युगलं पराजितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् विकसित भारत युवनेत्री संवादः देशस्य यूनः राष्ट्रस्य विकासयात्रायां सम्मिलितुम् अद्वितीयः उपक्रमः अस्ति। श्रीमोदिना अद्य युवकार्याणां क्रीडा राज्यमन्त्रिणा रक्षा खडसे इत्यनया 25-2000 राष्ट्रिय युव महोत्सवस्य विषये विकसित भारत युवनेत्री संवाद विषये च लिखितः एकः लेखः प्रसारितः। प्रधानमन्त्री अवदत् यत् एषः कार्यक्रमः विकसित भारतस्य दृष्टिं साकारं कर्तुं यूनां मस्तिष्कोर्जां सृजनशीलतां नेतृत्वं च दिशाप्रदानं वर्तते। प्रधानमन्त्री नरेन्द्रमोदी श्वः राष्ट्रिय युव दिवसस्य अवसरे नवदिल्ल्यां 25-2000 विकसित भारत युवनेत्री संवादे 300 युवनेतृभिः सह संवादं करिष्यति। विकसित भारत युवनेत्री संवादस्य प्रथमे दिने केन्द्रीय युवकार्यक्रम क्रीडामन्त्री डॉ मनसुख मांडविया अवोचत् यत् अयं कार्यक्रमः राजनीतिक सम्पर्कं विना राजनीतौ 1 लाख युवानः सम्मिलितुं प्रधानमन्त्रिणः स्वाधीनता दिवसस्य आह्वानस्य अनुरूपः वर्तते। तेनोक्तं यत् युवभिः सह संवादस्य अनन्तरं सर्वकारः विविध वार्षिक नेतृत्वेन सामाजिक सेवा कार्यक्रमान् आयोजयिष्यति। सर्वकारः तेभ्यः राष्ट्रियम् अन्ताराष्ट्रियं च मञ्चं प्रदास्यति। डॉ मांडविया अवोचत् यत् युवभिः संवादेन प्रतिष्ठितजनानां मार्गदर्शनं प्राप्यते। अयोध्यायां श्रीरामजन्मभूमि मन्दिरे रामलला प्रतिष्ठायाः वर्षपूर्तौ त्रिदिवसीयः प्रतिष्ठा द्वादशी उत्सवः अद्य आरब्धः। अस्मिन् अवसरे श्रीराममन्दिरे 500 किलोग्राम परिमितैः पुष्पैः सुसज्जितम्। दिनत्रये भगवतः श्रीरामस्य विशेषार्चनं विधीयते। प्रधानमन्त्रिणा नरेन्द्रमोदिना अयोध्यायां रामलला प्राणप्रतिष्ठायाः वर्षपूर्तौ देशवासिभ्यः शुभकामनाः प्रदत्ता। प्रधानमन्त्री एकस्मिन् सामाजिक सञ्चारपटले अवदत् यत् इदं मन्दिरं शताब्दानां त्यागस्य तपस्यायाः संघर्षस्य च अनन्तरं निर्मितम्। तेन इदम् अस्माकं संस्कृतेः अध्यात्मस्य च महत् रिक्थम् इति प्रतिपादितम्। गृहमन्त्री अमितशाह देशे मादकपदार्थानां समस्यायाः निराकरणाय केन्द्रस्य राज्यसर्वकाराणां च दृढप्रयासानाम् आह्वानम् अकरोत्। केन्द्रीय गृहमन्त्री अमितशाह अद्य राजधान्यां नवदिल्ल्यां मादकपदार्थतस्करणं राष्ट्रिय सुरक्षां च सम्बद्धस्य क्षेत्रीय सम्मेलनस्य अध्यक्षताम् अकरोत्। स्वापक नियन्त्रण ब्यूरो इत्यनेन आयोजितस्य अस्य सम्मेलनस्य उद्देश्यम् 8 राज्येषु उत्तरभारतस्य केन्द्रशासितप्रदेशेषु च विशेषावधानं सममेव मादकपदार्थतस्करणम् उद्दिश्य चिन्ता राष्ट्रियसुरक्षां च अस्य प्रभावः इति वर्तते।
भारत सर्वप्रथम हो। इस प्रकार के भारत का निर्माण करना है तो नशा मुक्त भारत के सिद्धि के बगैर ये नहीं हो सकता। केंद्र और राज्य मिलकर एक साथ एक प्लेटफॉर्म पर आकर दोनों सरकारें के सभी संबंधित विभागों ने मनोयोग के साथ योगदान देकर परिश्रम कर ये विजय हमने प्राप्त करनी ही पड़ेगी। श्री शाहेन उक्तं यत् प्रायः 24 लाख किलोग्राम परिमिताः मादकपदार्थाः निगडिताः। विगतेषु 10 वर्षेषु 850 सहस्रकोटिरूप्यतोप्यधिकानां मूल्यानां मादकपदार्थाः विनष्टीकृताः। अत्र अवसरे गृहमन्त्रिणा स्वापक नियन्त्रण ब्यूरो इत्यस्य भोपाल क्षेत्रीय नूतन कार्यालय परिसरम् अपि उद्घाटितम्। लगभग 1 लाख किलोग्राम मादक द्रव्य पदार्थ जिसका मूल्य 8600 करोड़ रुपया है, उसको अगले सप्ताह 10 दिन के अंदर जलाया जाएगा। और मैं मानता हूं कि इससे ये विनिष्टीकरण से एक मजबूत संदेश जनता के बीच में जाने वाला है। इसकी और संकल्पवान प्रयास वर्ष 2025 में हमारे होंगे। अवधेयं यत् ड्रग डिस्पोजल पखवाड़ा इति अभियानम् अद्यारभ्य जनवरी मासस्य 25 दिनाङ्कं यावत् प्रचलिष्यति। अस्मिन् अवधौ 11,400,200 कोटिरूप्यकाणां 93,740 किलोग्राम भारपरिमिताः पूर्वनिगडिताः मादकपदार्थाः नष्टाः भविष्यन्ति। उपराष्ट्रपतिः जगदीप धनखड़ः प्रावोचत् यत् परीक्षाणां साक्षात्काराणां सञ्चालने पारदर्शिता सार्वजनिकोत्तरदायित्वं च न केवलं निष्पक्षं भवितव्ये अपितु निष्पक्षं द्रष्टव्ये च। अद्य बेंगलुरुनगरे राज्य लोकसेवायोगानाम् अध्यक्षाणां 25 राष्ट्रिय सम्मेलने औद्घाटनिकोद्बोधने अमुनोक्तं यत् प्रशासनिक व्यवस्था अस्माकं संवैधानिक दृष्टेः संरक्षिका अपि वर्तते। उपराष्ट्रपतिना लोकसेवकेभ्यः अभिभावकैः समं कार्याचरणस्य आह्वानं कृतम्। इमे अस्माकं देशस्य भविष्यत्कालिकम् आधारं निर्मान्ति। तेनोक्तं यत् इदं पूर्वराष्ट्रपतेः डॉक्टर राजेन्द्र प्रसादस्य दृष्टिकोणम् आसीत् यत् एकः स्वतन्त्रः आयोगः निर्मातव्यः, यो हि कार्यकारी प्रभावमुक्तं स्यात्। उपराष्ट्रपतिना लोकसेवायोगानाम् एकमात्रम् एकीकृत्य नियुक्तिप्राधिकरणरूपे स्थापितुम् आह्वानं कृतम्, यत् हि राज्यानां केन्द्रसर्वकारस्य च मध्ये समन्वयस्य भावनाया कार्यं करोति। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। दिल्ली विधानसभा निर्वाचनात् प्राक् आम आदमी पार्टीति दलस्य भाजपेति दलस्य च मध्ये आरोप प्रत्यारोप प्रकरणं सञ्जायते। भाजपादलेन आम आदमी पार्टीति दलस्य नेतृत्वयुतस्य दिल्ली सर्वकारस्य कथित भ्रष्टाचार विषयकम् एकं गीतं प्रसारितम्। राजधान्यां नवदिल्ल्यां वार्ताहर सम्मेलने दिल्ली प्रदेश भाजपाध्यक्षः वीरेन्द्र सचदेव अधिक्षिपत् यत् पूर्व मुख्यमन्त्रिणा अरविन्द केजरीवालेन न केवलं दिल्लीवासिभ्यः मिथ्यालापः कृतः अपितु नागरिकाणाम् अपि अहितं कृतम्। सघन कुज्झिटिका कारणेन उत्तर पश्चिम भारते आगामि दिनद्वयं यावत् विद्युत् गर्जनेन सहैव वृष्टेः संभावना अपि विद्यते। विद्युत् विभागेन पश्चिम विक्षोभस्य कारणेन श्वः यावत् उत्तर पश्चिम भारतस्य केषुचित् भागेषु वर्षा हिमपातयोः संभावनायाः पूर्वानुमानं कृतम्। आकाशवाण्या सह वार्तालापे ऋतुविभागस्य वैज्ञानिकः डॉक्टर सोमासेन रॉयः प्रोक्तवती यत् उत्तरक्षेत्रेषु अस्य मासस्य 14 दिनाङ्कपर्यन्तं प्रातः रात्रौ च सघन कुज्झटिकायाः स्थितिः भवितुं शक्ष्यते। अपि च बैडमिण्टन प्रतिस्पर्धायां मलेशिया ओपन बैडमिण्टन स्पर्धायां पुरुषयुगलवर्गे उपान्त्यचक्रे दक्षिणकोरिया दलेन भारतस्य सात्विक साईराज रैंकीरेड्डी चिराग शेट्टी इत्यनयोः दलं पराजितम्।
क्वालालम्पुर नगरे क्रीडितायां स्पर्धायां दक्षिण कोरिया दलेन 11-21, 15-21 इत्यान्तरालेन